श्रीगुरुभ्यो नमः। श्रीगणेशाय नमः। श्रीखण्डदेवप्रणीतं भाट्टरहस्यं तस्य पेरिसूर्यनारायणशास्त्रिणा विरचितः यः खण्डदेवभवप्रकाशाख्यः ग्रन्थः अस्ति, तेन सह विवरणमत्र क्रियते। भाट्टरहस्यस्य मङ्गलाचरणं। स्मृत्वा स्मृत्वा मुरारातिं तत्प्रसादावलम्बनात् रहस्यं भट्टतन्त्रस्य विशदीकर्तुमीष्महे। यज्ञानाज्जैमिनीयोक्तिः स्फुटीभवति तत्त्वतः तद्रहस्यं खण्डदेवः प्रकाशयितुमुद्यतः इति भाट्टरहस्यस्य मङ्गलश्लोकद्वयमस्ति। स्मृत्वा स्मृत्वा मुरारातिं, मुरारातिः कृष्णः, तं मुरारातिं स्मृत्वा स्मृत्वा पुनः पुनः स्मृत्वा तत्प्रसाद अवलम्बनात्, कृष्णस्य प्रसादम् अवलम्ब्य आश्रित्य रहस्यं भट्टतन्त्रस्य रहस्यं विशदीकर्तुमीष्महे। भाट्टानां यः मीमांसायां सिद्धान्तः, तादृशसिद्धान्तस्य यद् रहस्यं तद् विशदीकर्तुं स्पष्टीकर्तुम् ईष्महे, समर्थाः भवेम। एवं यज्ञानात् जैमिनीयोक्तिः स्फुटीभवति तत्त्वतः, एतादृशभाट्टसिद्धान्तस्य यद् रहस्यमस्ति तादृशरहस्यज्ञानात् जैमिनीयोक्तिः स्फुटीभवति तत्त्वतः। जैमिनीयोक्तिः जैमिनीयसूत्रं, जैमिनीयसिद्धान्तः मीमांसायां, सः सिद्धान्तः तत्त्वतः स्फुटीभवति, स्पष्टतया अवगम्यते। अतः तद्रहस्यं खण्डदेवः प्रकाशयितुमुद्यतः। तस्मादेव अयं ग्रन्थकारः तद्यद् रहस्यमस्ति तत् प्रकाशयितुम् उद्युक्तः अस्ति इत्येवं रूपेण भगवतः नमस्काराख्यं मङ्गलमपि अत्र अस्ति। एवञ्च किम् अत्र ग्रन्थे प्रतिपाद्यते इत्येवं प्रतिज्ञा अपि अत्र श्लोकद्वयेन दृष्टिमस्ति। इदानीम् अस्य ग्रन्थस्य व्याख्याग्रन्थः अस्ति खण्डदेवभावप्रकाशः इति। महामहोपाध्यायैः श्री पेरि सूर्यनारायणशास्त्रिभिः अयं ग्रन्थः विरचितः। तस्य मङ्गलाचरणम् आहत्य 17 श्लोकाः वर्तन्ते। श्रुत्यन्तगम्यं सर्वस्य हेतुं मायिनमीश्वरं सत्यज्ञानानन्दरूपं ध्यायामि ब्रह्मनिर्गुणम्। श्रुत्यन्तगम्यं, श्रुत्यन्तः वेदान्तः, वेदान्तगम्यम् उपनिषद्गम्यम् इत्यर्थः। उपनिषद्गम्यम् ईश्वरं, स च ईश्वरः कीदृशः? सर्वस्य हेतुभूतः अस्ति। ईश्वरः उपनिषदा गम्यते, उपनिषदा अयं ज्ञातुं शक्यते। स च पुनः कीदृशः? सर्वस्य हेतुभूतः अस्ति, सर्वस्यापि जगतस्य निमित्तभूतः अस्ति। स च मायी वर्तते। तादृशमायिनम् ईश्वरं पुनः स च ईश्वरः कीदृशः इति चेत् सत्यज्ञानानन्दरूपं, सद्रूपमस्ति, सद्रूपः ईश्वरः अस्ति, ज्ञानरूपः अस्ति, आनन्दरूपः अस्ति। किञ्च श्रुत्यन्तगम्यम् इति उक्तमस्ति इति कृत्वा तदेव ब्रह्म अस्ति इत्येवम्। अतः सत्यज्ञानानन्दरूपं तद्यद् ब्रह्म, निर्गुणं ब्रह्म तद्ध्यायामि इत्येवं प्रथमः श्लोकः अस्ति। श्रीमेधादक्षिणामूर्तिं वटमूलनिवासिनं जगतः प्रकृतिं वन्दे मायिनं विभुमीश्वरम्। मेधादक्षिणामूर्तेः स्तुतिः। वटमूलनिवासिनं, वटमूले वसति अयं मेधादक्षिणामूर्तिः, तं वन्दे, जगतः प्रकृतिं वन्दे,
तत् प्रकृतिः इति शब्देन मूलभूतः, हेतुभूतः इत्यर्थः अत्र विवक्षितः। यथा अत्र सर्वस्य हेतुमित्युक्तं तद्वदत्र जगतः प्रकृतिमित्यनेन जगतः हेतुभूतः इत्यभिप्रायः विवक्षितः। मायिनं विभुमीश्वरं, स च विभुः अस्ति, ईश्वरः अस्ति, मायी च अस्ति, तादृशं दक्षिणामूर्तिं वन्दे। विद्याधिपतेः दक्षिणामूर्तेः स्तुतिः। कामान् सम्पूरयिष्यामि मच्छिष्याणां कलौ युगे इति प्रतिज्ञां कुर्वन्तं वेङ्कटेश्वरमाश्रये। तिरुपतिवेङ्कटेश्वरस्य स्तुतिः। कामान् सम्पूरयिष्यामि मच्छिष्याणां कलौ युगे, कलियुगे मम शिष्याणां, मम भक्तानामित्यर्थः। ये ये कामाः वर्तन्ते तान् सर्वानपि कामान् अहं सम्पूरयिष्यामि इति प्रतिज्ञां कृत्वा तिरुपतौ आसीनः यः अस्ति तं वेङ्कटेश्वरमाश्रये इत्येवं तस्यापि स्तुतिः। तेन ममापि कामस्य सम्पूर्तिर्भवति भवतु इत्येवमर्थः अत्र द्योत्यते। तदुत्तरकाले चन्द्रशेखरभारत्या हस्ताज्जातान् सुधीमणीन् अभिनवविद्यातीर्थान् प्रणमामि सदा गुरून्। शृङ्गगिरि जगद्गुरूणाम् अभिवन्दनं। चन्द्रशेखरभारतीमहास्वामिनः तेषां शिष्याः अभिनवविद्यातीर्थमहास्वामिनः तेषामत्र स्तुतिरस्ति। चन्द्रशेखरभारत्या हस्ताज्जातान् सुधीमणीन्, चन्द्रशेखरभारतीमहास्वामिनां हस्तात् जातान् इत्यस्य तेषां शिष्याः इत्यर्थः। सुधीमणीन् विदुषु एते अत्यन्तं शोभमानाः, विद्वत्सु एते अत्यन्तं शोभमानाः, तान् अभिनवविद्यातीर्थान् गुरून् अहं सदा प्रणमामि इत्येवम्। विद्यातीर्थकरोद्भूतं प्रमाणपदभूषणं मीमांसाद्वयनिष्णातं भारतीतीर्थमाश्रये। पुनः तेषां शिष्याः भारतीतीर्थमहास्वामिनः तेषामत्र स्तुतिरस्ति। विद्यातीर्थकरोद्भूतम्, अभिनवविद्यातीर्थाः ये पूर्वं प्रतिपादिताः तेषां शिष्याः प्रमाणपदभूषणं, प्रमाणं तर्कादिशास्त्रं, पद इत्यनेन व्याकरणादिशास्त्रं, तद् भूषणं, तेषु एते भूषणप्रायाः वर्तन्ते, सकलशास्त्रनिष्णाताः वर्तन्ते। मीमांसाद्वयनिष्णातं, पूर्वोत्तरमीमांसाद्वयं, पूर्वमीमांसा उत्तरमीमांसा वेदान्तः इति यद्मीमांसाद्वयं तेषु निष्णातं भारतीतीर्थमाश्रये। अनेन चतुर्ष्वपि शास्त्रेषु एते निष्णाताः इत्यंशः द्योत्यते। तादृशान् गुरून् अहम् आश्रये, तादृशान् गुरून् आश्रयत्वेन तेभ्यः नमस्कारः इत्यपि अर्थः द्योत्यते, विर्ज्यते, अभिव्यज्यते। वन्दे अभिनवविद्याश्रीभारतीतीर्थरूपिणौ शृङ्गेरी दक्षिणाम्नाय शारदापीठनायकौ। अभिनवविद्यातीर्थमहोदयाः, भारतीतीर्थमहोदयाः महास्वामिनः ये वर्तन्ते तयोः उभयोः अपि नमस्कारः। तौ च शृङ्गेरी दक्षिणाम्नाय शारदापीठस्य नायको वर्तेते। एवं तुङ्गातरङ्गिणीतीरपूताश्रमनिवासिनोः वेदशास्त्रसमुद्धर्तोः स्वामिनोरस्तु मङ्गलम्। तुङ्गा इति शृङ्गगिरौ विद्यमाना नदी। तुङ्गायाः या तरङ्गिणी वर्तते तादृशतरङ्गिणी तीरं, तादृशतीरेण पूतः आश्रमः, तस्मिन् आश्रमे एते स्वामिनः निवसन्ति। अतः तुङ्गा तरङ्गिणीतीर पूत आश्रमनिवासिनोः स्वामिनोः तौ च पुनः कीदृशं वर्तेते, वेदशास्त्रसमुद्धर्तोः, वेदस्य शास्त्रस्य समुद्धरणकर्तारो वर्तेते, तयोः स्वामिनोः मङ्गलमस्तु इत्येवम्। आर्यः प्रसादो धर्मात्मा वेङ्कटेश्वरसत्प्रभोः
स्तुत्यस्य कृपयां भूयात् भाजनं सम्पदाम्। इदानीं वेङ्कटेश्वरसत्प्रभोः कृपा अनुरोधेन सर्वसम्पदां भाजनं भूयात्। एवं रूपेण पुनः तत्र वेङ्कटेश्वरस्यापि पुनः स्तुतिः दृश्यते। स्वतन्त्रभारतो देशो गान्धिना क्षमयार्जितः नेह्रू बहदुरशास्त्रिभ्यां लालितः परजा मुदा इन्दिरागान्धिबाहुभ्यां पाल्यमानो निरीतिकं चैनाभिजनयोधानां जेता सङ्ग्राममूर्धसु वेदशास्त्रपुराणानामाकरः शुभकर्मणां धर्मेण रक्षन् जयतु प्रजाशास्त्राभिवर्धकः। इत्येवं त्रिषु श्लोकेषु तत्काले देशस्य या स्थितिरासीत् तां स्थितिं द्योतयति, किञ्च देशस्य ये पालकाः तेषामपि अत्र स्तुतिः द्रष्टुं शक्यते। अत्र निरीतिकम् इति समीचीनतया इत्येवम् अर्थः अस्ति, अन्यः सर्वोऽप्यर्थः स्पष्टः एव अस्ति। तदुत्तरकाले गौतमान्वयसम्भूतः पेरिवंशाब्धिचन्द्रमाः सर्वेश्वरसुतो धीरः सोमदेव्यास्तु गर्भजः। गौतमान्वयसम्भूतः, गौतमकुले उत्पन्नः इत्यस्य गौतमगोत्रसम्बन्धी इत्यर्थः। पेरिवंशाब्धिचन्द्रमाः, पेरि इत्युपनाम, तादृशपेरि इत्युपनामयुक्तः यः वंशः अस्ति, तादृशवंशात्मकः यः अब्धिः, तेषु चन्द्रमाः इव शोभमानः। सर्वेश्वरसुतः, सर्वेश्वरसंज्ञकस्य पुरुषस्य सुतः, सोमदेव्यास्तु गर्भजः, सोमदेवी इति मातुः गर्भात् उत्पन्नः धीरः। सोमदेवी समाश्लिष्टवामाङ्गो बहुशास्त्रवित् जैमिनीये च काणादे पाणिनीये सुविस्तृते। सोमदेव्याः समाश्लिष्टवामाङ्गः बहुशास्त्रवित्, पुनः सोमदेवी सम्बन्धी सोमदेव्याः अधिपतिः इत्येवं रूपेण, पतिः इत्येवं रूपेणाप्यर्थः अत्र भवति। बहुशास्त्रवित्, बहुषु शास्त्रेषु निष्णातः, तदेव अत्र अग्रे उच्यते। जैमिनीये च काणादे पाणिनीये सुविस्तृते शब्दखण्डे बहुविधे कृतभूरिपरिश्रमः पदवाक्यप्रमाणज्ञः सूर्यनारायणः सुधीः। केषु शास्त्रेषु निष्णातता अस्ति इत्येवम् अत्र लिखितं। जैमिनीये मीमांसायां, काणादे वैशेषिके इति, काणादे इति वैशेषिके इति सामान्यतः कणादशास्त्रस्य सम्बन्धित्वात्, परन्तु अत्र तर्कशास्त्रमित्यर्थः स्वीकर्तुं शक्यते। पाणिनीये व्याकरणशास्त्रे सुविस्तृते पाणिनीये शास्त्रे, तत्रापि शब्दखण्डे, अत्र शब्दखण्डे इति सर्वत्र अन्वयते। जैमिनीये शब्दखण्डे, काणादे शब्दखण्डे, सुविस्तृते पाणिनीये शब्दखण्डे बहुविधे कृतभूरिपरिश्रमः। एतेषु सर्वेष्वपि शास्त्रेषु यः शब्दखण्डस्य विषयः, तत्र बहु परिश्रमः कृतः अस्ति। पदवाक्यप्रमाणज्ञः, पदं व्याकरणशास्त्रं, वाक्यं मीमांसाशास्त्रं, प्रमाणं न्यायशास्त्रम् इत्येषु त्रिषु शास्त्रेषु निष्णातः सूर्यनारायणसुधीः, सूर्यनारायणसंज्ञकः कश्चन सुधीः विद्वान् अस्ति। अयं प्रकृतग्रन्थकारः। रहस्यं भट्टतन्त्रस्य विवृणोति यथामति यद्यप्यत्यन्त यथामति। भट्टतन्त्रस्य यद् रहस्यं खण्डदेव विरचितं, तस्य यथामति विवरणं करोति अयं ग्रन्थकारः इत्येवम्। यद्यप्यत्यन्तगम्भीरः खण्डदेववचः क्रमः तथापि महतो यत्नात् बहुग्रन्थसमीक्षणात् पादाम्बुजध्यानसंलब्धज्ञानवैभवात्। खण्डदेवग्रन्थः कीदृशः इति चेत् यद्यप्यत्यन्तगम्भीरः, अत्यन्तगम्भीरः, तथा
अर्थविशेषः ज्ञातुं झटिति ज्ञातुं न शक्यते। तादृशः अस्ति खण्डदेववचः क्रमः। खण्डदेवस्य वचनं तथा वर्तते यद्यपि, तथापि महतो यत्नात् बहुग्रन्थसमीक्षणात्, बहु प्रयत्नानुरोधेन बहूनां ग्रन्थानां समीक्षणं कृत्वा किञ्च गुरुपादाम्बुजध्यानसंलब्धज्ञानवैभवात्, गुरूणां पादाम्बुजध्यानेन, चरणकमलध्यानेन संलब्ध प्राप्तं यज्ञानं तादृशज्ञानवैभवानुरोधेन खण्डदेवकृतिं गुरुवीं विशदीकर्तुमीष्महे। खण्डदेवस्य महान्यः ग्रन्थः वर्तते। तस्य व्याख्यानं कर्तुं वयमुद्युक्ताः समर्थाश्च भवेम इत्येवं। मुदन्तनोतु विदुषां प्रकाशः कृपया हरेः। इदं यद् व्याख्यानमस्ति, इदं विदुषां मुदन्तनोतु, सन्तोषं वितनोतु, हरेः कृपया कृपानुरोधेन एवं सन्तोषं वितनोतु इत्येवं रूपेण प्रकाशः इत्यनेन अत्र ग्रन्थस्य संज्ञा खण्डदेवभावप्रकाशः। अयं यः भावप्रकाशः ग्रन्थः सः विदुषां मुदन्तनोतु हरेः कृपानुरोधेन इत्येवं रूपेण अत्र मङ्गलाचरणं दृष्टमस्ति व्याख्याग्रन्थस्य। इदानीं मूलग्रन्थस्य यद् मङ्गलाचरणं स्मृत्वा स्मृत्वा मुरारातिमिति, तस्य व्याख्यानम् अवतरणिका च अत्र अस्ति, अग्रे अस्ति। मीमांसकमते विध्यर्थ आख्यातार्थ धात्वर्थ सुबर्थ निरूपणपूर्वकं भाट्टमतसम्बन्धि शाब्दबोध प्रक्रियाव्युत्पादनपरं भाट्टरहस्यनामकं प्रकरणमारभमाणः श्रीमान् खण्डदेवः निर्विघ्नपरिसमाप्तये कृतस्य श्रीकृष्णस्मरणरूपस्य मङ्गलस्य शिष्याः अप्येवं कुर्युः इति शिष्यशिक्षायै निबन्धनं कुर्वन् चिकीर्षितं प्रतिजानीते स्मृत्वा स्मृत्वेति इत्येवं मङ्गलाचरणस्य अवतरणिका अत्र द्रष्टुं शक्यते। मीमांसकानां मते विध्यर्थः कः, विधेः अर्थः कः, आख्यातस्य अर्थः कः, धातोरर्थः कः, सुपाम् अर्थः कः इति निरूपणपूर्वकतया भाट्टमतसम्बन्धि शाब्दबोधप्रक्रिया व्युत्पादनपरम्। भाट्टमतसम्बन्धि कुमारिलभट्टपादप्रभृतिभिः या मीमांसा विशेषतः निरूप्यमाणा अस्ति, मीमांसाशास्त्रं यत् निरूप्यमाणमस्ति, तत्सम्बन्धी शाब्दबोधप्रक्रियायाः व्युत्पादनम् अनेन ग्रन्थेन क्रियते। तदर्थं भाट्टरहस्यनामकं प्रकरणमारभमाणः। इत्येतेषां सर्वेषाम् अंशानां यथा सुस्पष्टतया बोधो भवतु इत्येतदर्थम् अयं ग्रन्थः आरब्धः इत्येवं। तादृशः श्रीमान् खण्डदेवः निर्विघ्नपरिसमाप्तये, कस्यचित् ग्रन्थस्य आरम्भे सामान्यतः शिष्टाचारानुरोधेन मङ्गलाचरणं दृश्यते। अस्य मङ्गलाचरणस्य किं प्रयोजनम् इत्येवमत्र उक्तं, निर्विघ्नपरिसमाप्तये इति। विघ्नः मध्ये मा भूत् इत्येतदर्थं विघ्नरहिततया अस्य ग्रन्थस्य समाप्तिर्भवतु इत्येतदर्थं मङ्गलाचरणं कृतं। तदपि कीदृशं, श्रीकृष्णस्मरणरूपं मङ्गलाचरणमस्ति। मुरारातिं स्मृत्वा स्मृत्वा इत्यस्ति, अनेन श्रीकृष्णस्य स्मरणं भवति, तेन स्मरणात्मकं मङ्गलाचरणम् इत्येवम्। स्तु मङ्गलाचरणं कृतं तस्य निबन्धनं किमर्थम् इत्येतदत्र उच्यते। शिष्याः अप्येवं कुर्युः। यदि मङ्गलाचरणं ग्रन्थकारेण कृतं परन्तु ग्रन्थादौ न लिखितं, तर्हि शिष्याः अन्यथा चिन्तयेयुः। कथं ग्रन्थकारेण मङ्गलाचरणं कृतं न वा इति न ज्ञायते शिष्यैः तत्काले। तर्हि मङ्गलाचरणमकृत्वापि ते कदाचित् ग्रन्थं पठेयुः। अतः तथा मा भूत् इत्येतदर्थं शिष्याः अप्येवं कुर्युः। शिष्याः अपि मङ्गलाचरणं कृत्वैव ग्रन्थस्य
पठनं कुर्युः इत्येतदर्थम् एतादृशशिष्यशिक्षार्थं निबन्धनं निबन्धनं कुर्वन् निबन्धनं लेखनं ग्रन्थादौ लेखनं करोति इति तथा कुर्वन् चिकीर्षितं प्रतिजानीते यत् तेन कर्तुम् इष्टं तस्य प्रतिज्ञां करोति इत्येवं रूपेण अवतरणिका अस्ति। स्मृत्वा स्मृत्वा इति पुनः पुनः स्मृत्वा इत्यर्थः। वीप्सा अस्ति तस्मात् पुनः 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 स्मृत्वा। स्मृधातोः स्मृत्वा इत्यस्य व्याकरणप्रक्रियानुरोधेन अर्थः उच्यते। स्मृधातोः समानकर्तृकयोः पूर्वकाले आभीक्ष्ण्ये क्त्वा द्विर्भावश्च समानकर्तृकयोः पूर्वकाले क्त्वा अस्ति तत्रापि पुनः आभीक्ष्ण्ये पौनः पुन्ये तत्र क्त्वा वर्तते इति कृत्वा द्विर्भावः द्विवारं स्मृत्वा स्मृत्वा इत्येवं द्विवारं द्विर्भावः दृश्यते। मुरारातिं स्मृत्वा स्मृत्वा मुरारातिमित्यस्ति। मुरारातिशब्दस्य अर्थः उच्यते मुरस्य असुरस्य अरातिं शत्रुं श्रीकृष्णं। मुरः इति कश्चित् असुरः तस्य असुरस्य अरातिः अरातिशब्दस्य शत्रुः इत्यर्थः। अतः अरातिं शत्रुं कः मुररूप असुरस्य शत्रुः इति चेत् श्रीकृष्णः। अतः मुरारातिमित्यनेन श्रीकृष्णं स्मृत्वा तत्प्रसाद अवलम्बनात् श्रीकृष्ण अनुग्रहधारणात् इत्येवं व्याख्यानं। तत्प्रसादः श्रीकृष्णस्य प्रसादः प्रसादशब्दस्य अनुग्रहः इत्येवं व्याख्यानं कृतं। तद् अवलम्बनात् तद्धृत्वा रहस्यं भट्टतन्त्रस्य इत्यग्रे अस्ति। तत्र भट्ट इति पदस्वारस्यमुच्यते। प्रभाकरमतव्युदासाय आह भट्टेति। मीमांसायां मतत्रयं बहु प्रसिद्धमस्ति। एकं कुमारिलभट्टपादप्रभृतिभिः प्रवर्तितं भाट्टमतं तदुत्तरकाले प्रभाकरमिश्रमतं मुरारिमिश्रमतम् इत्येवम् आहत्य मतत्रयमस्ति। अतः अत्र प्रभाकरमतव्युदासाय भट्ट इति शब्दः तावत् तत्र कृतः। भट्टतन्त्रसिद्धान्ते इत्यत्र भट्ट इति पदानुरोधेन प्रभाकरमतनिरासः अत्र क्रियते इत्येवम्। तदेव अत्र उक्तं कुमारिलभट्टसिद्धान्तप्रतिपादकपूर्वमीमांसाशास्त्रस्य भट्टतन्त्र इति शब्दस्य अर्थः उच्यते। कुमारिलभट्टसिद्धान्तप्रतिपादकं यत् पूर्वमीमांसाशास्त्रं तस्य रहस्यम् इत्यस्य निगूढम् अर्थम् इत्यर्थः। निगूढः यः अर्थः सः रहस्यशब्देन अभिधीयते। अत एवाह विशदीकर्तुमिति। अत एव यस्मात् सः निगूढः अर्थः तस्मादेव तस्य विशदीकरणम् अपेक्षते स्पष्टीकरणम् अपेक्षते। तस्मादेवाह विशदीकर्तुम् इति। अविशदं विशदं कर्तुम् इत्येवं पूर्वं तत् अस्पष्टमासीत् इदानीं स्पष्टीक्रियते अनेन ग्रन्थेन। निगूढं स्थितः एव अर्थः जिज्ञासूनां स्पष्टप्रतिपत्त्यर्थं विशदीक्रियते इत्येवं। तत्र निगूढतया स्थितः यः अर्थः अस्ति ये जिज्ञासवः वर्तन्ते ते एतान् निगूढतया स्थितान् अर्थान् झटिति स्पष्टतया ग्रहीतुं न प्रभवन्ति। अतः तेषां स्पष्टप्रतिपत्त्यर्थम् अहं विशदीकरवाणि सुलभया वाचा विशदीकरवाणि इत्यर्थः। तेन नेयं स्वकपोलकल्पना इत्याशयः। भाट्टतन्त्रसिद्धान्ते विद्यमानः यः निगूढः अंशः तस्य स्पष्टीकरणार्थः एव अयं ग्रन्थः अस्ति। न तु अयं ग्रन्थः स्वकपोलकल्पितः। मया तु नूतनतया किञ्चित् कल्पयित्वा नोच्यते। अपि तु वस्तुतः कुमारिलभट्टसिद्धान्ते यः निगूढः अर्थः अस्ति तस्यैव प्रतिपादनमत्र क्रियते इत्येवम्। विशदीकर्तुम् ईष्महे इति अस्ति। ईष्महे शब्दस्य अर्थः उच्यते समर्थाः भवामः। तादृशविशदीकरणे वयं समर्थाः भवामः इत्येवम्
ईष्महे शब्दस्य अर्थः। अत्र ग्रन्थे विशदीकरिष्यमाणं रहस्यमेतत्। अस्मिन् ग्रन्थे कस्य कस्य रहस्यस्य स्पष्टीकरणं भविष्यति इत्यग्रे निरूप्यते। रहस्यमेतत् यत् लोकवेदसाधारण्येन तिङर्थः प्रवर्तन तया इष्टसाधनत्वादिकमनुमीयते। एवं लोके वा वेदे वा भवतु लिङर्थः प्रवर्तन। गाम् आनयेत् अथवा यजेत इत्येवं लौकिकवाक्ये वा भवतु वैदिकवाक्ये वा भवतु यः लिङ् प्रयोगः अस्ति तादृश लिङ् इत्यस्य यः अर्थः सः प्रवर्तन इति स्वीकार्यम् इति भाट्टानां मतं। तस्य निरूपणमत्र क्रियते। तया प्रवर्तनया तया इष्टसाधनत्वादिकमनुमीयते। तया लिङ्गर्थभूतप्रवर्तनया इष्टसाधनत्वादिकमनुमीयते। आदिशब्देन कृतिसाध्यत्वं प्रवर्तनानुरोधेन इष्टसाधनत्वं कृतिसाध्यत्वम् इत्येतद्वयम् अनुमीयते। अनेन इष्टसाधनत्वं कृतिसाध्यत्वं लिङ्गर्थः न भवति, अपि तु लिङ्गर्थानुरोधेन अनुमीयमानं भवति इत्येवम् अंशः अत्र उक्तः भवति। अपरं विषयिताविशेषः लिङ्गादिपदशक्यतावच्छेदकः। लिङ्गादिपदानां शक्यतावच्छेदकः कः इति चेत् विषयिताविशेषः। अत्र व्यापारत्वं विषयिताविशेषः, इच्छात्वविशेषः इत्येवम् अनेके पक्षाः वर्तन्ते। तत्र एकः पक्षः विषयिताविशेषः इत्येवं रूपेण। कृतिमुख्यविशेषकत्वमेव भट्टसम्मतम्। अयमपि अपरः सिद्धान्तः अत्र निरूप्यते। वैयाकरणैस्तु धात्वर्थमुख्यविशेषकशाब्दबोधः स्वीक्रियते। नैयायिकैः प्रथमान्तार्थमुख्यविशेषकः शाब्दबोधः स्वीक्रियते। परन्तु भाट्टैस्तु कृतिमुख्यविशेषकः शाब्दबोधः स्वीक्रियते इत्यंशः अत्र निरूप्यते। लक्षणावृत्त्यतिरिक्ता गौणी। गौणी इति काचन वृत्तिः सा लक्षणायामेव अन्तर्भवति। अतः वृत्तिद्वयमेव शक्तिः लक्षणा इति परमतं। नैयायिकैस्तथा उच्यते। परन्तु मीमांसकैः लक्षणापेक्षे गौणीवृत्तिः अतिरिक्ता इति स्वीक्रियते। तस्यापि अत्र निरूपणम् अस्ति। आख्यातस्य कृतिवाचकत्वम्। आख्यातस्य कर्तृकर्मभाववाचकत्वं वैयाकरणानां क्लुप्तमस्ति। लः कर्मणि च भावे च आक्रमकेभ्यः इत्यादि सूत्रानुरोधेन। परन्तु मीमांसकैः आख्यातस्य कृतिरर्थः इत्येवं निरूप्यते। तस्यापि उपपादनं सयुक्तिकम् उपपादनमत्र दृश्यते। तत्र कर्त्रादौ लक्षणा तत्र कर्त्रादौ लक्षणा। तत्र नाम आख्यातस्य कर्त्रादौ लक्षणा। इदं सूत्रानुसारेण मीमांसकैः प्रतिपाद्यते। लः कर्मणि इत्यत्र लकारस्य कर्तृवाचकत्वं तैः उच्यते। परन्तु अस्माभिः कर्तृलक्षकत्वम् इत्युच्यते। कर्त्रादौ लक्षणा स्वीक्रियते कर्तरिप्रयोगे। कर्माख्यातस्य अपि भावनावाचकत्वं। कर्माख्यातस्थलेपि भावना नियमेन बुध्यते। तत्र वैलक्षण्यं परमतानुरोधेन चिन्त्यते च नैयायिकैः कर्माख्यातस्थले कृतेः बोधः आख्यातेन नाङ्गीक्रियते। यद्यपि कृतिः शक्यार्थः तथापि नियमेन कर्माख्यातस्थले फलादिकं लक्ष्यते। तदत्र उच्यते। अस्माकं तु कर्माख्यातस्थलेपि भावना एव शाब्दबोधे बुध्यते इत्येवम्। कारकाणां भावनायामेव अन्वयः न धात्वर्थे। अयमपि अपरः मीमांसकानां सिद्धान्तः। कारकाणां भावनायामेव अन्वयः स्वीक्रियते, धात्वर्थे अन्वयः स्वीक्रियते। नैयायिकैः वैयाकरणैश्च कारकाणां धात्वर्थे अन्वयः स्वीक्रियते। अस्माभिस्तु
धात्वर्थस्यापि कारकत्वम् अङ्गीक्रियते इति कृत्वा कारकाणां परस्परम् अन्वयः न भवति इत्यस्मात् हेतोः धात्वर्थे कारकाणाम् अन्वयः न भवति, अपि तु कृतौ एव कारकाणाम् अन्वयः इति सिद्धान्तः तदत्र निरूप्यते। धात्वर्थस्य कर्मत्व-करणत्व अन्यतरसम्बन्धेन भावनायाम् अन्वयः। अयमपि एकः सिद्धान्तः। पचति इत्यत्र पाकं करोति, पाकेन करोति इति द्वेधा विग्रहः दृश्यते स्थितिभेदेन। सामान्यतः पाकं करोति इति द्वितीयान्ततया विग्रहः। यदि ओदनं पचति इत्यस्ति तर्हि ओदनं पाकेन करोति इति तृतीयान्ततयापि विग्रहः लोके बहुधा दृश्यते। तदनुसारेण धात्वर्थस्य कृतौ अन्वयः निश्चेतुं शक्यते। पाकं करोति इत्यस्ति इति कृत्वा धात्वर्थस्य कर्मत्वेन अन्वयः, पाकेन करोति इत्यस्ति इति कृत्वा धात्वर्थस्य करणत्वेन अन्वयः इत्यपि मीमांसकानां मतं तदत्र निरूप्यते। अतः कर्मत्व-करणत्व अन्यतरसम्बन्धेन भावनायाम् अन्वयः। आख्यातस्य करोति समानार्थकतया तदर्थभावनायाः अपि एककर्मकत्वनियमः। आख्यातस्य करोति समानार्थकत्वमस्ति इति पाकं करोति, पचति पाकं करोति इति विवरणानुरोधेन करोति समानार्थकत्वम् आख्यातस्य अस्ति। करोति हि क्रीधातुः, तस्य समानार्थकत्वम् अस्ति। तर्हि करोतेः एककर्मकत्वनियमः अस्ति इति कृत्वा आख्यातस्यापि आख्यातार्थभावनायाः अपि एककर्मकत्वनियमः इति सिद्धान्तः व्यवस्थाप्यते। अत एव उद्देशानेकत्वप्रयुक्तवाक्यभेदो न। तत्र यस्माद् एककर्मकत्वं, तत्र भावनायाः एककर्मकत्वं, धातोः पुनः अपरं किञ्चित् कर्म भविष्यति, अनेन उद्देशानेकत्वप्रयुक्तवाक्यभेदस्यादित्यादि नास्ति। भावनायाः एककर्मकत्वानुरोधेनैव अस्माकम् अत्र विचारः भवति इत्येतस्माद् हेतोः अत्र वाक्यभेदादिकं न आपादनीयम् इत्येवम्। अत एव उद्देशानेकत्वप्रयुक्तवाक्यभेदः न भविष्यति। धातुः सकर्मकः वा अकर्मको वा भवतु, आख्यातवाच्यभावना तु नित्यं सकर्मिका इत्येवम्। अत्र धातोः सकर्मकत्वं वा भवतु अकर्मकत्वं वा भवतु, यथा पठतीति सकर्मकधातुर्वा भवतु, भवतीत्यकर्मकधातुर्वा भवतु, आख्यातवाच्या भावना नित्यं सकर्मिका भवति। सा सर्वदा भवति इत्यस्मिन् स्थले विद्यमानाया आख्यातवाच्या भावना सा सकर्मिका एव भवति इत्येवम्। नामार्थानां भावनायामेव अन्वयः, न तु तेषां परस्परमन्वयः। नामार्थाः प्रातिपदिकार्थाः इत्यर्थः। तेषां प्रातिपदिकार्थानां भावनायामेव अन्वयः, परस्परमन्वयः नास्ति। परमते घटः सुन्दरः, रामः सुन्दरः इत्यदि उच्यते, सुन्दररूपनामार्थस्य प्रातिपदिकार्थस्य अभेदसम्बन्धेन रामरूपप्रातिपदिकार्थे नामार्थे अन्वयः इष्यते। तद्वदस्माभिः न स्वीक्रियते इति। अतः नामार्थानां भावनायामेव अन्वयः। सुन्दरः रामः इत्यादौ सुन्दररूपनामार्थस्य रामरूपनामार्थस्य उभयोरपि नामार्थयोः भावनायामेव अन्वयः स्वीक्रियते। परस्परम् अभेदेन अन्वयः नास्ति एवं, न तु तेषां परस्परमन्वयः। कारकाणां परस्परमन्वयः न भवति इत्यस्माद् हेतोः। किञ्च शेषषष्ठ्यर्थस्यापि भावनायाम् एव अन्वयः। अयमपि अस्माकमेकः सिद्धान्तः। राज्ञः पुरुषः इत्यत्र यः तत्र षष्ठी शब्दः श्रूयते अथवा या षष्ठी विभक्तिः श्रूयते राज्ञः इत्यत्र, तदर्थस्य स्वत्वादिरूपस्य स्वामित्वादिरूपस्य भावनायामेव अन्वयः स्वीक्रियते इत्येवम्। तत्र सामान्यतः राजशब्दादनन्तरं विद्यमानायाः षष्ठ्याः यः अर्थः स्वत्वादिरूपः,
तस्य पुरुषे एव अन्वयः सर्वमतसिद्धः, तथापि मीमांसकैः भावनायामेव अन्वयः स्वीक्रियते व्युत्पत्त्यनुरोधेन इति। पूर्वम् एकः नियमः उक्तः, न तु तेषां परस्परमन्वयः इत्यत्र कारकाणां परस्परमन्वयो न भवति इति। षष्ठ्याः यः अर्थः तत्तु कारकं न भवति, तस्मात् तस्य भावनायाम् अन्वयः इति निर्बन्धो नास्ति इति शङ्कायां पुनः उक्तं तस्यापि अर्थस्य कारकत्वाभावेपि तस्य भावनायामेव अन्वयः स्वीक्रियते इत्येव। दम्पत्योः कर्तृत्वम् अखण्डोपाधिरूपम् इमं परपक्षः। दम्पत्योः व्यासज्यवृत्ति एकं कर्तृत्वं स्वीक्रियते। सामान्यतः कर्तृत्वं पुरुषभेदेन भिद्यते चेदपि दम्पत्योः अखण्डोपाधिरूपम् एकं व्यासज्यवृत्तिकर्तृत्वं स्वीक्रियते इति इदमपि मीमांसकानाम् एकं मतमस्ति, सिद्धान्तः अस्ति। भावाख्यातस्यापि कृतिबोधकत्वं। स्थीयते सुप्यते इति भावाख्यातस्थलेपि आख्यातेन कृतिर्बुध्यते इति मीमांसकस्य। सुप्यते इत्यत्रापि कृतिरस्ति, परमते तावत् सुप्यते स्वापानुकूलकृतिर्नाङ्गीक्रियते, एतैस्तु अङ्गीक्रियते, मीमांसकैः अङ्गीक्रियते। अतः भावाख्यातस्यापि कृतिबोधकत्वम्। ज्ञाधातोः ज्ञानजन्या ज्ञेयनिष्ठा ज्ञातता फलम् अर्थः। तर्हि ज्ञाधातुस्थले ज्ञानेन जायमाना या ज्ञातता सा च ज्ञेयनिष्ठा विषयादिनिष्ठा इति। इयं या ज्ञातता रूपफलमस्ति सः अर्थः। तदाश्रयत्वेन घटादीनां मुख्यमेव कर्मत्वं। तादृशज्ञाततां ज्ञातताश्रयत्वेन घटस्य मुख्यं कर्मत्वं नाम घटं जानाति इति शब्दप्रयोगः यदि स्वीक्रियते, वाक्यप्रयोगः स्वीक्रियते, तत्र घटस्य मुख्यं कर्मत्वं नास्ति इति परमते। एतेषां तु मते तस्यापि मुख्यं कर्मत्वं वक्तुं शक्यते। कथम् इति चेत् ज्ञानजन्य या ज्ञातता तदाश्रयत्वं घटस्य अस्ति इति कृत्वा धात्वर्थजन्यफलशालित्वं घटस्य वक्तुं शक्यते इति कृत्वा मुख्यं कर्मत्वमेव प्रतिपादयितुं शक्यते इति। सुविभक्तौ न लक्षणा इत्यस्य न सार्वत्रिकत्वं। सुविभक्तौ लक्षणा न ग्राह्य। अत्र नियमः कर्मणि द्वितीया एव, द्वितीयायाः कर्म एव अर्थः इत्येव नियमः अस्ति इति कृत्वा विभक्त्या अर्थान्तरं लक्षयितुं न शक्यते इत्येव इति एकं मतं। सुविभक्तौ न लक्षणा, अर्थान्तरं लक्षयितुं न शक्यते। अर्थान्तरं लक्षयितुं नाम कारकान्तरं द्वितीयायाः करणत्वमर्थः इति न भवति, तृतीयायाः कर्मत्वम् इत्यर्थः न भवति इति। परन्तु इदं सार्वत्रिकं नास्ति, वेदे अङ्गीकर्तुं शक्यते। अत एव सक्तूञ्जुहोति इत्यत्र द्वितीयायाः करणत्वेपि लक्षणा स्वीक्रियते। प्रयाजशेषेण हवींशभिघारयति इत्यत्र प्रयाजशेषेण इति तृतीयायाः प्राचीनैः कर्मत्वेपि लक्षणा स्वीक्रियते इति। अतः सुविभक्तौ न लक्षण इति तु लोके वैदिकस्थले तु स्वीकर्तुं शक्यते इत्यभिप्रेत्य न सार्वत्रिकत्वम् इत्येवम् अयं सिद्धान्तः अत्र निरूप्यते। कारकाणां निपाततद्धितबोध्यार्थेऽप्यन्वयः इत्यादि। कारकाणां निपातार्थे अन्वयः विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुमसाम्प्रतम् इत्यादि, निपात असाम्प्रतमित्यादि तदनुरोधेन कारकाणाम् अन्वयः भवितुमर्हति। तद्धितबोध्यार्थेऽपि कृतपूर्वी इत्यादिष्वपि इति तद्धितस्थलेपि तत्र तदर्थः यः वर्तते कृतिः तत्र अर्थः इति व्यवस्थाप्यते, विशेषेण विधेया कृतिर्भासते इति। तत्र कारकाणाम् अन्वयः अपि मीमांसकैः स्वीक्रियते। अतः कारकाणां निपाततद्धितबोध्यार्थेऽप्यन्वयः स्वीक्रियते इत्येवंशोऽपि अत्र प्रतिपाद्यते। इत्येवं रूपेण अत्र एतद्ग्रन्थप्रतिपाद्याः अंशाः निरूपिताः वर्तन्ते। तदुत्तरकाले द्वितीयश्लोकस्य व्याख्यानमस्ति।
एतद् रहस्यज्ञानात् एतन्मूलभूतं जैमिनीयं शास्त्रं सुज्ञातं भवतीत्याह यज्ञानात्। द्वितीयः श्लोकः अस्ति यज्ञानात् जैमिनीयोक्तिः स्फुटीभवति तत्त्वतः तद्रहस्यं खण्डदेवः प्रकाशयितुमुद्यतः इति द्वितीयश्लोकः। तस्य अत्र एतद् रहस्यज्ञानात् इदानीम् एतावद् यद् निरूपितं यावन्तः विषयाः अस्मिन् ग्रन्थे प्रतिपाद्याः भवन्ति इति निरूपितं तद् रहस्यज्ञानात् एतन्मूलभूतं जैमिनीयं शास्त्रम् एतस्य सर्वस्यापि विषयस्य मूलभूतं यत् जैमिनीयं शास्त्रं वर्तते मीमांसाशास्त्रं तत् सुज्ञातं भवति सम्यक् ज्ञातुं शक्यते इत्यभिप्रायेण यज्ञानात् इति तस्य व्याख्यानं यद् रहस्यज्ञानादित्यर्थः यज्ञानादित्यस्य यद् रहस्यज्ञानात् जैमिनीयोक्तिः द्वादशलक्षणी जैमिनीयोक्तिः जैमिनीयसूत्रं द्वादशाध्यायेषु वर्तते इति द्वादशलक्षणी तत्त्वतः याथार्थेन यथार्थतः यथा अर्थः अर्थम् अनुल्लङ्घ्य इत्येवं यथा अस्ति तथैव अस्माभिः ज्ञातुं शक्यते। खण्डदेवः इति इदानीम् अत्र खण्डदेवः प्रकाशयितुमुद्यतः इत्यत्र श्लोके खण्डदेवशब्दः प्रयुक्तः तत्र विचारः क्रियते स्वनामोत्कीर्तनं कीर्त्यनुवृत्त्यर्थं स्वस्य नाम स्वेन न ग्राह्यं सामान्यतः परन्तु अत्र ग्रन्थकारेण स्वनामग्रहणं कृतमस्ति किमर्थम् इति चेत् स्वनामोत्कीर्तनं किमर्थं कीर्त्यनुवृत्त्यर्थं अस्य ग्रन्थस्य विद्वत्सु यदि मान्यता भवति तर्हि स्वस्य नाम्नः अपि कीर्तिर्भवति स्वस्य कीर्तिर्भविष्यति इत्येवं नामानुरोधेन स्वस्य कीर्तिर्भवति तथा भवतु इत्येतदर्थं नाम्नः अत्र निर्देशः अस्ति इति तत्र शङ्कामुद्भाव्य वार्यते न च आत्मनाम गुरोर्नाम नामातिकृपणस्य च श्रेयस्कामो न गृह्णीयात् ज्येष्ठापत्यफलत्रयोः इत्यस्ति आत्मनः नाम गुरोः नाम अतिकृपणस्य नाम इत्येतेषां त्रयाणां नामग्रहणं न कर्तव्यं केन न कर्तव्यं श्रेयस्कामेन न कर्तव्यं तदेव उक्तं श्रेयस्कामः मम श्रेयः भवतु इति यः कामयते तेन एतेषां त्रयाणां यानि नामानि वर्तन्ते तानि न ग्राह्याणि वर्तन्ते इति न गृह्णीयात् किञ्च ज्येष्ठापत्यकलत्रयोः प्रथमः यः पुत्रः ज्येष्ठापत्यं कलत्रं स्वस्य पत्न्याः नाम अपि स्वेन न ग्राह्यं प्रथमपुत्रस्यापि नाम न ग्राह्यम् इत्येवं श्रेयस्काम न गृह्णीयात् इत्येवमस्ति अतः अत्र पञ्चपुरुषाः ये निर्दिष्टाः तेषां नाम न ग्राह्यमित्यस्ति तत्र आत्मनाम इत्यस्ति स्वस्य नाम स्वेन न ग्राह्यं यः श्रेयः मम भवतु इति इच्छति तेन तथा न कर्तव्यम् इत्येवं परन्तु अत्र खण्डदेवेन तु कृतं निषेधोल्लङ्घनं स्मृत्या तु निषेधः अस्ति निषेध उल्लङ्घनं कथं कर्तुं शक्यते अतः इदं स्मृतिविशेषादिदमयुक्तं स्वनामग्रहणमयुक्तम् इति न च वाच्यं किमर्थं श्राद्धे विवाहे सङ्कल्पे अथ आपत्कालादिषु क्वचित् स्वनामग्रहणं कुर्वन् श्रेयस्कामोऽप्यदोषभाक् इति स्मृत्यन्तरमस्ति इति तदपवादस्मृत्यन्तरे आदिपदेन प्रतिज्ञायाः सङ्ग्रहेण प्रतिज्ञावाक्यघटकतया स्वनामग्रहणे दोषभावात् इत्येवं तत्र श्राद्धे विवाहे सङ्कल्पे श्राद्धादु विवाहकाले सङ्कल्पकरणकाले अथ आपत्कालादिषु क्वचित् आपत्कालः अस्ति चेत् कदाचित् फलविशेषे स्थितिविशेषे यदि आपत्कालः अस्ति अवस्थाविशेषे वा स्वनामग्रहणं कुर्वन् यदि स्वस्य नाम स्वेन ग्रहणं क्रियते चेत् श्रेयस्कामोऽप्यदोषभाक् अत्र पूर्वमुक्तं श्रेयस्कामः न गृह्णीयात् अत्र श्रेयस्कामपुरुषः स्वनामग्रहणं करोति चेदपि सः दोषभाग् न भवति इत्येवम् उक्तमस्ति
इति तदपवादस्मृत्यन्तरे पूर्वोक्ता या स्मृतिः आत्मनाम गुरोर्नाम इति या स्मृतिः तस्याः स्मृतेः अपवादभूता स्मृतिरस्ति श्राद्धे विवाहे इति स्मृतिः। अतः तदपवादस्मृत्यन्तरे आदिपदेन प्रतिज्ञायाः सङ्ग्रहेण अत्र आपत्कालादिषु क्वचिदित्यत्र आदिशब्दः अस्ति। आदिशब्देन प्रतिज्ञायाः अपि सङ्ग्रहणं कर्तुं शक्यते। प्रकृतस्थले खण्डदेवः प्रकाशयितुमुद्यतः इति प्रतिज्ञावाक्यमस्ति। अत्र सङ्कल्पः इत्यपि वक्तुं शक्यते, प्रतिज्ञायाः अपि आदिशब्देन ग्रहणं कर्तुं शक्यते। तेन प्रतिज्ञायाः सङ्ग्रहेण प्रतिज्ञावाक्यघटकतया स्वनामग्रहणे दोषाभावात्। प्रतिज्ञावाक्यघटकत्वेन नाम प्रतिज्ञावाक्ये स्वनामग्रहणं यदि क्रियते चेत् दोषो नास्ति इति स्मृतौ एव निरूपितमस्ति इति कृत्वा ग्रन्थकारः स्वनामोल्लेखनं प्रतिज्ञावाक्ये करोति। प्रकृतस्थले खण्डदेवः प्रकाशयितुमुद्यतः इति प्रतिज्ञावाक्ये कृतवान् अस्ति इति कृत्वा दोषो नास्ति इत्येवं स्पष्टमधिकमन्यत्र इदमन्यत्र स्मृत्यादिषु द्रष्टव्यम्। इदानीम् अनुबन्धचतुष्टयं निरूप्यते। भट्टतन्त्रार्थ अवबोधनोपयोगिनः निगूढाः पदार्थाः विषयाः। अस्य ग्रन्थस्य विषयाः के इति पूर्वमेव निरूपिताः वर्तन्ते। विषयाः निरूपिताः वर्तन्ते। ते भट्टतन्त्र अर्थ अवबोधन उपयोगिनः वर्तन्ते। ते अर्थाः ते च विषयाः अत्र भवन्ति। निगूढाः पदार्थाः विषयाः पूर्वमेव निरूपिताः। तज्ज्ञाने जैमिनि प्रतिपादित अनुष्ठानोपयोगिधर्माधर्मज्ञानं प्रयोजनं। विषयः निरूपितः, प्रयोजनमुच्यते। एतेषां विषयाणां ज्ञाने सति जैमिनि प्रतिपादितं यत् धर्माधर्मज्ञानं तच्च कीदृशम् अनुष्ठानोपयोगि। सामान्यतः कदाचित् किञ्चित् ज्ञानं भवति चेत् तत् अनुष्ठानपर्यवसानं न भवति, इदमित्थमस्ति इत्येव भवति। परन्तु मीमांसाशास्त्रे अनुष्ठानपर्यन्तं तत्र विषयः भवति। अतः जैमिनिप्रतिपादित अनुष्ठानोपयोगी यद्धर्माधर्मज्ञानं तत् प्रयोजनम् इत्येवं यज्ञयागाद्यनुष्ठान उपयोगः अस्ति इति। तादृशधर्माधर्मज्ञानम् अनेन सम्पाद्यते इति ग्रन्थस्य प्रयोजनमपि निरूपितम्। अधिकारी कः? तज्जिज्ञासुरधिकारी। एतेषां पदार्थानां ज्ञानं मम भवतु इति यः इच्छति सः अधिकारी। प्रतिपाद्यप्रतिपादकभावः सम्बन्धः। ग्रन्थः प्रतिपादकः, एते विषयाः प्रतिपाद्याः इति अनयोः मध्ये ग्रन्थविषयोर्मध्ये प्रतिपाद्यप्रतिपादकभावः सम्बन्धोऽप्यस्ति इति अनुबन्धचतुष्टयम् अनेन श्लोकद्वयेन बोध्यते, सूच्यते इत्येवम्। अत्र अंशाः निरूपिताः वर्तन्ते। प्रथमद्वितीयमङ्गलश्लोकयोः व्याख्यानं खण्डदेवभावप्रकाशरूपव्याख्यानानुसारेण व्याख्यानमस्माभिर्दृष्टं। तदुत्तरकाले धर्मलक्षणविचारः अस्ति। इदम् अग्रिमकक्षायां पश्यामः। नमस्कारः।